श्रीमातृपितृचरणारविन्दस्तोत्रम्। सत्त्वज्जीवप्रदात्री च विद्याविनयबोधिनी धात्री गुणस्वरूपाय मृताख्येति विश्रुता। काश्यपान्वयसम्भूतः ज्ञानवैराग्यभाजनं राधाकृष्णगुरुः साक्षात् सर्वशास्त्रविशारदः। ताभ्यं समग्ररूपाभ्यां वंशदैवतमूर्तिभ्यां वन्दे मातृपितृश्रीपादपद्मद्वयं निरन्तरम्। तयोः पुत्रो विदितात्मतुलसी नामधेयवान् भक्त्या प्रणम्य चरणौ प्रार्थये पितृमङ्गलम्। ॐ नमो अमृतकृष्णाय महनीय गुणात्मने सर्वलोकशरण्याय पितृदेवाय मङ्गलम्। चरणयोस्ते पितरौ प्रणामः।